अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोजातपवशिष्याम् अवपश्चात्तार अवपुरस्तार अवोत्तरात्तार अवदक्षिणात्तार अवचोर्ध्वात्तार अवाधातार सर्वतो मां समन्दात् स्वाहा त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदं तत्तस्तिष्ठति सर्वं जगदं वयलयमेष्यति सर्वं जगदं वै प्रत्येति त्वं भूमिरापो नरो निरो नभः त्वं चत्वारि वाक्पदानि स्वाहा त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्रोतः नित्यं त्वं शक्तित्रयात्मकः त्वं ध्यायन् नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रः त्वं ब्रह्मपूर्वोत्तरो स्वाहा पूर्वमुच्चार्य वरादि तदनन्तरम् अगस्वारः अभिनयनिवृद्धम् धारेण वृद्धम् एतत्त्वमनुस्वरूपम् ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् विन्दुरुत्तररूपम् नादसन्धानम् संस्कृतः स्तुतिः वैशा गणेशविद्या गणकऋषिः निरवधिकायत्री ग्रन्थः गणपतिदेवता ॐ गणपतये नमः स्वाहा वक्रतुण्डाय धीमहि तन्नो रन्तिः प्रचोदयात् स्वाहा रक्तं लंबोदरं शोर्वकर्णगौरकलाशलां रक्तगन्धारुलिप्तां रक्तपुष्पैर्योगितां रक्तानुकं पिण्डेवं जगत्कारणवच्युताम् आविर्भूतञ्जलिन्यासो प्रकृते पुरुषावताम् एवं ध्यायितो नित्यं स योगी योगिनारायणः प्रादपदये नमो गणपतये नमः प्रमदपदये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमोदये नमः स्वाहा